हवेश्वस्त भयन्द्वेन्धनास्तनुभम्भुषेम मह्यं नमन्ताम् प्रदिशश्चरस्रस्त्वयाध्यक्षेण प्रतनाजयेम मम देवामि हवे सन्तु सर्व इन्द्रावन्तो मरुतो विष्णुरग्निः ममान्तरिक्षमुरुगोपमस्तु मह्यं वातः पवतां कामे अस्मिन् मयि देवाद्रविणमायजन्ताम् मय्याशीरस्तु मयि देवहूतिः दैव्याहोतरावलिषन्दपूर्वेरिष्टास्याम तनुवासुवीराः मह्यं यजन्तु ममयानि हव्याकोतिः सत्या मनसो मे अस्तु ये नो मानिकाङ्कतमच्चनाहं विश्वे देवासो अधिवोचता मे देवी षडुर्वीरुणः कृणोत विश्वे देवास इह वीरयध्वम् महास्महि प्रजयामा तनुभिर्मारधामद्विषते सोमराजन् आज्ञर्मण्यं प्रतिनुदन् पुरस्तादब्धो गोपाः परिपाहिनस्त्वम् प्रत्यञ्जायन्तु निगुतः पुनस्ते मैषाम् चित्तम् प्रबुधा विनेशत् धाता धातृणाम् भुवनस्य यस्पतिर्देवगौ सवितारमभिवादिशाहम् इमै यज्ञमश्विनोभा बृहस्पतिर्देवाः पातु यजमानन्यर्थात् उरुव्यचानो महिषः शर्म यगौ सदस्मिन् हवे पुरुहोतः पुरुक्षु स नः प्रजाये हर्यश्व मृडयेन्द्रमानो रेषो मापरादाः येन सपत्ना पते भवन्त्विन्द्राग्निभ्यामव बाधामहेतान् वसवो रुद्रादित्या उपरि स्पृशं मा क्रञ्चेत्तारमधिराजमक्रन् अर्वाञ्चमिन्द्रमोदाहवामहे यो गोजिद्धनजिदश्वजिद्यः इमन्न यज्ञम् विहवेजुषस्वास्य कर्म हरिव मेदिनम् त्वा संसृष्टम् धनम् धनम् संसृष्टम् संसृष्टम् धनामुभयामुभयम् धनम् संसृष्टम् संसृष्टम् धनामुभयम् संसृष्टमिति संसृष्टम् धनामुभयामुभयम् धनम् धनामुभयम् समाकृतम् समाकृतमुभयम् धनम् धनामुभयम् समाकृतम् उभयम् समाकृतम् समाकृतमुभयामुभयम् समाकृतमस्मभ्यामस्मभ्यम् समाकृतमुभयामुभयम् समाकृतमस्मभ्यम् समाकृतमस्मभ्यामस्मभ्यम् समाकृतम् समाकृतमस्मभ्यम् दत्ताम् दत्तामस्मभ्यम् समाकृतम् समाकृतमस्मभ्यम् दत्ताम् समाकृतमिति सम् आकृतम् अस्मभ्यम् दत्ताम् दत्तामस्मभ्यामस्मभ्यम् दत्ताम् वरुण वरुण दत्तामस्मभ्यामस्मभ्यम् दत्ताम् वरुणः दत्ताम् वरुण वरुण दत्ताम् दत्ताम् वरुणश्च च वरुण दत्ताम् दत्ताम् वरुणश्च वरुणश्च च वरुणो वरुणश्च मन्युर्मन्युश्च वरुणो वरुणश्च मन्युः च मन्युर्मन्युश्च च मन्युः मन्युरिति मन्युः भि
भियं दधाना दधाना भियं भियं दधाना हृदयेषु हृदयेषु दधाना भियं भियं दधाना हृदयेषु दधाना हृदयेषु हृदयेषु दधाना दधाना हृदयेषु शत्रावशत्रावो हृदयेषु दधाना दधाना हृदयेषु शत्रावः हृदयेषु शत्रावशत्रावो हृदयेषु हृदयेषु शत्रावः पराजितासः पराजितासश्शत्रावो हृदयेषु हृदयेषु शत्रावः पराजितासः शत्रावः पराजितासः पराजितासश्शत्रावशत्रावः पराजितासो अपापपराजितासश्शत्रावशत्रावः पराजितासो अपापराजितासो अपापपराजितासः पराजितासो अपनिन्यपपराजितासः पराजितासो अपनि पराजितास इति पराजितासः अपनिन्यपापनिलायन्दाल्लयन्दान्यपापनिलायन्दाम् निलायन्दान्लयन्दान्निलायन्दाम् लयन्दामिति लयन्दाम् जीमूतस्येव भवति भवति जीमूतस्येव जीमूतस्येव भवति प्रतीकम् प्रतीकम् भवति जीमूतस्येव जीमूतस्येव भवति प्रतीकम् जीमूतस्येवेति जीमूतस्य इव भवति प्रतीकम् प्रतीकम् भवति भवति प्रतीकम् यद्यत् प्रतीकम् भवति भवति प्रतीकम् यत् प्रतीकम् यद्यत् प्रतीकम् प्रतीकम् यद्वल्मि वल्मि यत्प्रतीकम् प्रतीकम् यद्वल्मि यद्वर्मि वर्मि यद्यद्वल्मि याति याति वर्मि यद्यद्वल्मि याति वल्मी याति याति वल्मी वल्मी याति समदाम् समदाम् याति वर्मी वल्मी याति समदाम् याति समदाम् समदाम् याति याति समदाम् उपस्था उपस्थे समदाम् याति याति समदाम् उपस्थे समदाम् उपस्था उपस्थे समदाम् समदाम् उपस्थे समदामिति समदाम् उपस्थ इत्युपस्थे अनाविद्धया तन्वा तन्वानाविद्धयानाविद्धया तन्वा जय जय तन्वानाविद्धयानाविद्धया तन्वा जय तन्वा जय जय तन्वा तन्वा जय त्वं तञ्जाय तन्वा जय त्वं जय त्वं तञ्जाय जय त्वं ससत्वञ्जाय जय त्वं सः त्वं ससत्वं त्वं सत्त्वा त्वा सत्त्वं त्वं सत्त्वा सत्त्वा त्वा ससत्त्वा वर्माणो वर्माणस्त्वा ससत्त्वा वर्माणः वर्माणो वर्माणस्त्वा त्वा वर्माणो महिमा महिमा वर्माणस्त्वा त्वा वर्माणो महिमा वर्माणो महिमा महिमा वर्माणो वर्माणो महिमा पिबर्तु पिबर्तु महिमा वर्माणो वर्माणो महिमा पिबर्तु महिमा पिबर्तु पिबर्तु महिमा महिमा पिबर्तु पिबर्त्विति पिबर्तु फाल्गुने मासि पूर्णायाम् उत्तरक्षेन्दुवासरे गोविन्दराजो भगवान् प्रादुराशीर्महामुने श्रियः कान्दाय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्
Oh,
ఉన్న పుట్ట పాదవా గదా పద్మ అంకిత పాదవా అంకుశ గుళిశ ధ్వజారేఖ అంకిత పాదవా శంఖ చక్ర గదా పద్మ అంకిత పాదవా అంకుశ గుళిశ ధ్వజారేఖ అంకిత పాదవా పంకజ సనన హృదయ దల్లి నలివ పాదవా పంకజ సనన హృదయ దల్లి నలివ సంకటహరణ వెంకటేశన దివ్య పాదవా సంకటహరణ వెంకటేశన దివ్య పాదవా ఇక్కో నోడే అక్కో నోడే ఇక్కో నోడే రంగనాథన పుట్ట పాదవా సిక్కితే శ్రీలక్ష్మీపతియ దివ్య పాదవా ఇక్కో నోడే రంగనాథన పుట్ట పాదవా లక్ష్మీ అంకదల్లి నలిత పాదవా జలజ సననాభీష్టవల్ల సలిసువ పాదవా లలనే లక్ష్మీ అంకదల్లి నలిత పాదవా జలజ సననాభీష్టవల్ల సలిసువ పాదవా మల్లర గెలిదు కంసాసురన కొండ పాదవా మల్లర గెలిదు కంసాసురన కొండ పాదవా అండజ హనుమ భుజ తొలుపువ దివ్య పాదవా
प्रयच्छ प्रयच्छ